अथ 30 सर्गः। गृहम् प्रविष्टे सुग्रीवे विमुक्ते गगने घनैः वर्षरात्रे स्थितो रामः कामशोकाभिपीडितः पाण्डुरम् गगनम् दृष्ट्वा विमलम् चन्द्रमण्डलम् शारदीम् रजनीम् चैवम् दृष्ट्वा ज्योत्स्नानुलेपनाम् कामवृत्तम् च सुग्रीवम् नष्टाम् च जनकात्मजाम् दृष्ट्वा कालमतीतम् च मुमोह परमातुरः स तु संज्ञामुपागम्य मुहूर्तान्मतिमान् नृपः मनस्थामपि वैदेहीम् चिन्तयामास राघवः दृष्ट्वा च विमलम् व्योमगतविद्युद्बलाहकम् सारसारावसङ्घुष्टम् विललापार्तया गिरा आसीनः पर्वतस्याग्रे हेमधातु विभूषिते शारदम् गगनम् दृष्ट्वा जगाम मनसा प्रिया सारसारावसन्नादैः सारसारावनादिनी याश्रमे रमते बाला साद्यमे रमते कथम् पुष्पितांश्चासनान् दृष्ट्वा काञ्चनानिव निर्मलान् कथम् सा रमते बाला पश्यन्ती मामपश्यति या पुरा कलहंसानाम् कलेन कलभाषिणी बुध्यते चारु सर्वाङ्गी साद्यमे रमते कथम् निस्वनम् चक्रवाकानाम् निशम्य सहचारिणाम् पुण्डरीकविशालाक्षी कथमेषा भविष्यति सरांसि सरितो वापीः काननानि वनानि च ताम् विना मृगशावाक्षीम् चरन्नाद्य सुखम् लभे अपि ताम् मद्वियोगाच्च सौकुमार्याच्च भामिनीम् सुदूरम् पीडयेत् कामः शरद्गुणनिरन्तरः एवमादिनरः श्रेष्ठो विललापनृपात्मजः विहङ्ग इव सारङ्गः सलिलम् त्रिदशेश्वरात् ततश्चञ्चूर्यरम्येषु फलार्थी गिरिसानुषु ददर्श पर्युपावृत्तो लक्ष्मीवाल्लक्ष्मणोऽग्रजम् स चिन्तया दुःसहया परीतम् विसञ्ज्ञमेकम् विजने मनस्वी भ्रातुर्विषादात् त्वरितोऽतिदीनः समीक्ष्य सौमित्रिरुवाच दीनम् किमार्यकामस्य वशम् गतेन किमात्मपौरुष्यपराभवेन अयम् ह्रिया संह्रियते समाधिः किमत्र योगेन निवर्ततेन क्रियाभियोगम् मनसः प्रसादम् समाधियोगानुगतम् च कालम् सहाय सामर्थ्यमदीनसत्त्वस्वकर्म हेतुम् च कुरुष्व तात न जानकी मानववंशनाथ त्वया सनाथा सुलभा परेण न चाग्निचूडाञ्ज्वलितामुपेत्य न दह्यते वीरवरार्ह कश्चित् सलक्षणम् लक्ष्मणमप्रधृष्यम् स्वभावजम् वाक्यमुवाच रामः हितम् च पथ्यम् च नयप्रसक्तम् ससामधर्मार्थसमाहितम् च निःसंशयम् कार्यमवेक्षितव्यम् क्रियाविशेषोऽप्यनुवर्तितव्यः न तु प्रवृद्धस्य दुरासदस्य कुमारवीर्यस्य फलम् च चिन्त्यम् अथ पद्मपलाशाक्षीम् मैथिलीमनुचिन्तयन् उवाच लक्ष्मणम् रामो मुखेन परिशुष्यत तर्पयित्वा सहस्राक्षः सलिलेन वसुन्धरा निर्वर्तयित्वा सस्यानि कृतकर्मा व्यवस्थितः दीर्घगम्भीरनिर्घोषाः शैलद्रुमपुरोगमाः विसृज्य सलिलम् मेघाः परिशान्ता नृपात्मजा नीलोत्पलदलश्यामाः श्यामीकृत्वा दिशो दश विमदा इव मातङ्गाः शान्तवेगाः पयोधराः जलगर्भा महावेगाः कुटजार्जुनगन्धिनः चरित्वा विरताः सौम्यवृष्टिवाताः समुद्यताः घनानाम् वारणानाम् च मयूराणाम् च लक्ष्मण नादः प्रस्रवणानाम् च प्रशान्तः सहसा नघा अभिवृष्टा महामेघैर्निर्मलाश्चित्रसानवः अनुलिप्ता इवाभान्ति गिरयश्चन्द्ररश्मिभिः शाखासु सप्तच्छदपादपानाम् प्रभासु तारार्कनिशाकराणाम् लीलासु चैवोत्तमवारणानाम् श्रियम् विभज्याद्य शरत्प्रवृत्ता सम्प्रत्यनेकाश्रयचित्रशोभा लक्ष्मीः शरत्कालगुणोपपन्ना सूर्याग्रहस्तप्रतिबोधितेषु पद्माकरेष्वभ्यधिकम् विभाति
सप्तच्छदानाम् कुसुमोपगन्धी षट्पादवृत्तैरनुगीयमानः मत्तद्विपानाम् पवनानुसारी दर्पम् विनेष्यन्नधिकम् विभाति अभ्यागतैश्चारुविशालपक्षैः स्मरप्रियैः पद्मरजोऽवकीर्णैः महानदीनाम् पुलिनोपयातैः क्रीडन्ति हंसाः सह चक्रवाकैः मदप्रगल्भेषु च वारणेषु गवाम् समूहेषु च दर्पितेषु प्रसन्नतो यासु च निम्नगासु विभाति लक्ष्मीर्बहुधा विभक्ता नभः समीक्ष्याम्बुधरैर्विमुक्तम् विमुक्तबर्हाभरणावनेषु प्रिया स्वरक्ता विनिवृत्तशोभागतोत्सवाध्यानपरामयूराः मनोज्ञगन्धैः प्रियकैरणल्पैः पुष्पातिभारावनताग्रशाखैः सुवर्णगौरैर्नयनाभिरामैरुद्योतितानीव वनान्तराणि प्रियान्वितानाम् नलिनी प्रियाणाम् वने प्रियाणाम् कुसुमोद्गतानाम् मदोत्कटानाम् मदलालसानाम् गजोत्तमानाम् गतयोद्यमन्दाः व्यक्तन्नभः शस्त्रविधौतवर्णम् कृशप्रवाहानि नदीजलानि कल्हारशीताः पवनाः प्रवान्ति तमो विमुक्ताश्च दिशः प्रकाशाः सूर्यातपक्रामणनष्टपङ्का भूमिश्चिरोद्घाटितसान्द्ररेणुः अन्योन्यवैरेण समायुतानामुद्योगकालोऽद्य नराधिपानाम् शरद्गुणाप्यायितरूपशोभाः प्रहर्षिताः पांसु समुत्थिताङ्गाः मदोत्कटाः सम्प्रति युद्धलुब्धा वृषागवाम् मध्यगता नदन्ति समन्मथा तीव्रतरानुरागाकुलान्विता मन्दगतिः करेणुः मदान्वितम् सम्परिवार्य यान्तम् वनेषु भर्तारमनुप्रयाति त्यक्त्वा वराण्यात्मविभूषितानि बर्हाणि तीरोपगता नदीनाम् निर्भर्त्स्यमाना इव सारसौघैः प्रयान्ति दीना विमनामयूराः वित्रास्य कारण्डवचक्रवाकान् महारवैर्भिन्नकटागजेन्द्राः सरस्वबद्धाम्बुजभूषणेषु विक्षोभ्य जलम् पिबन्ति व्यपेतपङ्कासु सवालुकासु प्रसन्नतोयासु स गोकुलासु ससारसारावविनादितासु नदीषु हंसानि पतन्ति हृष्टाः नदीघनप्रस्रवणोदकानामतिप्रवृद्धानिलबर्हिणानाम् प्लवङ्गमानाम् च गतोत्सवानाम् ध्रुवम् रवाः सम्प्रति सम्प्रणष्टाः अनेकवर्णाः सुविनष्टकाया नवोदितेष्वम्बुधरेषु नष्टाः क्षुधार्दिता घोरविषाबिलेभ्यश्चिरोषिता विप्रसरन्ति सर्पाः चञ्चच्चन्द्रकरस्पर्श हर्षोन्मीलिततारका अहो रागवती सन्ध्या जहाति स्वयमम्बरम् रात्रिः शशाङ्कोदितसौम्यवक्त्रा तारागणोन्मीलितचारुनेत्रा ज्योत्स्नाम् शुकप्रावरणा विभाति नारीव शुक्लाम् शुकसंवृताङ्गी विपक्वशालिप्रसवानि भुक्त्वा प्रहर्षिता सारसचारुपङ्क्तिः नभः समाक्रामति शीघ्रवेगावातावधूताग्रथितेव माला सुप्तैकहंसम् कुमुदैरुपेतम् महाह्रदस्थम् सलिलम् विभाति घनैर्विमुक्तम् निशिपूर्णचन्द्रम् तारागणाकीर्णमिवान्तरिक्षम् प्रकीर्णहंसाकुलमेखलानाम् प्रबुद्धपद्मोत्पलमालिनीनाम् वाप्युत्तमानामधिकाद्य लक्ष्मीर्वराङ्गनानामिव भूषितानाम् वेणुस्वरव्यञ्जिततूर्यमिश्रः प्रत्यूषकाले निलसम्प्रवृत्तः सम्मूर्च्छितो गर्गरगोवृषाणामन्योन्यमापूरयतीव शब्दः नवैर्नदीनाम् कुसुमप्रहासैर्व्याधूयमानैर्मृदुमारुतेन धौतामलक्षौमपटप्रकाशैः कूलानिकाशैरुपशोभितानि वनप्रचण्डा मधुपानशौण्डाः प्रियान्विताः षट्चरणाः प्रहृष्टाः वनेषु मत्ताः पवनानुयात्राम् कुर्वन्ति पद्मासनरेणुगौराः
जलम् प्रसन्नम् कुसुमप्रहासम् क्रौञ्चस्वनम् शालिवनम् विपक्वम् मृदुश्च वायुर्विमलश्च चन्द्रः शंसन्ति वर्षव्यपनीतकालम् मीनोपसन्दर्शितमेखलानाम् नदीवधूनाम् गतयोऽद्यमन्दाः कान्तोपभुक्तालसगामिनीनाम् प्रभातकालेष्विव कामिनीनाम् सचक्रवाकानि सशैवलानि काशैर्दुकूलैरिव संवृतानि सपत्ररेखाणि सरोचनानि वधूमुखानीव नदीमुखानि प्रफुल्लबाणासनचित्रितेषु प्रहृष्टषट्पादनिकूजितेषु गृहीतचापोद्यतदण्डचण्डः प्रचण्डचापोद्यवनेषु कामः लोकम् सुवृष्ट्या परितोषयित्वा नदीस्तटाकानि च पूरयित्वा निष्पन्नसस्याम् वसुधाम् च कृत्वा त्यक्त्वा नभस्तोयधराः प्रणष्टाः दर्शयन्ति शरन्नद्यः पुलिनानि शनैः शनैः नवसङ्गमसव्रीडा जघनानीव योषितः प्रसन्नसलिलाः सौम्यकुरराभिविनादिताः चक्रवाकगणाकीर्णा विभान्ति सलिलाशयाः अन्योन्यबद्धवैराणाम् जिगीषूणाम् नृपात्मजा उद्योगसमयः सौम्यपार्थिवानामुपस्थितः इयम् सा प्रथमा यात्रा पार्थिवानाम् नृपात्मजा न च पश्यामि सुग्रीवमुद्योगम् च तथाविधम् असनाः सप्तपर्णाश्च कोविदाराश्च पुष्पिताः दृश्यन्ते बन्धुजीवाश्च श्यामाश्च गिरिसारुषु हंससारसचक्राह्वैः कुररैश्च समन्ततः पुलिनान्यवकीर्णानि नदीनाम् पश्य लक्ष्मण चत्वारो वार्षिका मासा गता वर्षशतोपमाः मम शोकाभितप्तस्य तथा सीतामपश्यतः चक्रवाकीव भर्तारम् पृष्ठतोऽनुगतावनम् विषमम् दण्डकारण्यमुद्यानमिव चाङ्गना प्रिया विहीने दुःखार्ते हृतराज्ये विवासिते कृपाम् न कुरुते राजा सुग्रीवो मयि लक्ष्मण अनाथो हृतराज्योऽहम् रावणेन च धर्षितः दीनो दूरगृहः कामी माम् चैव शरणम् गतः इत्येतैः कारणैः सौम्य सुग्रीवस्य दुरात्मनः अहम् वानरराजस्य परिभूतः परन्तपः सकालम् परिसङ्ख्याय सीतायाः परिमार्गणे कृतार्थः समयम् कृत्वा दुर्मतिर्नावबुध्यते स किष्किन्धाम् प्रविश्य त्वम् ब्रूहि वानरपुङ्गवम् मूर्खम् ग्राम्यसुखे सक्तम् सुग्रीवम् वचनान् मम अर्थिनामुपपन्नानाम् पूर्वम् चाप्युपकारिणाम् आशाम् संश्रुत्य यो हन्ति स लोके पुरुषाधमः शुभम् वा यदि वा पापम् यो हि वाक्यमुदीरितम् सत्येन परिगृह्णाति स वीरः पुरुषोत्तमः कृतार्था ह्यकृतार्थानाम् मित्राणाम् न भवन्ति ये तान्मृतानपि क्रव्यादाः कृतघ्नान्नोपभुञ्जते नूनम् काञ्चन पृष्ठस्य विकृष्टस्य मया रणे द्रष्टुमिच्छसि चापस्य रूपम् विद्युद्गणोपमम् घोरम् ज्यातलनिर्घोषम् क्रुद्धस्य मम संयुगे निर्घोषमिव वज्रस्य पुनः संश्रोतुमिच्छसि काममेवम् गतेऽप्यस्य परिज्ञाते पराक्रमे त्वत्सहायस्य मे वीर न चिन्ता स्यान्नृपात्मजा यदर्थमयमारम्भः कृतः परपुरञ्जय समयम् नाभिजानाति कृतार्थः प्लवगेश्वरः वर्षाः समयकालम् तु प्रतिज्ञाय हरीश्वरः व्यतीतांश्चतुरो मासान् विहरन्नावबुध्यते सामात्यपरिषत्क्रीडन् पानमेवोपसेवते शोकदीनेषु नास्मासु सुग्रीवः कुरुते दयाम् उच्यताम् गच्छ सुग्रीवस्त्वया वीरमहाबला मम रोषस्य यद्रूपम् ब्रूयाश्चैनमिदम् वचः न स सङ्कुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीवमावालिपथमन्वगाः एक एव रणे वाली शरेण निहतो मया त्वाम् तु सत्यादतिक्रान्तम् हनिष्यामि सबान्धवम् यदेवम् विहिते कार्ये यद्धितम् पुरुषर्षभा
तत्तद्ब्रूहि नरः श्रेष्ठत्वरकालव्यतिक्रमः कुरुष्व सत्यम् मम वानरेश्वर प्रतिश्रुतम् धर्ममवेक्ष्य शाश्वतम् मा वालिनम् प्रेतगतोऽयमक्षये त्वमद्य पश्येर्मम चोदितः शरैः स पूर्वजम् तीव्रविवृद्धकोपम् लालप्यमानम् प्रसमीक्ष्य दीनम् चकार तीव्राम् मतिमुग्रतेजा हरीश्वरे मानववंशवर्धनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 30 सर्गः।